सर्वेभ्यो नमस्कारः। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। नवमः श्लोकः। दृष्ट्वा सम्भृतसम्भ्रमः कमलभूस्त्वत्पादपाथोरुहे हर्षावेशवशं वदो निपतितः प्रीत्या कृतार्थी भवन् जानास्येव मनीषितं मम विभो ज्ञानं तदापादय द्वैताद्वैतभवत्स्वरूपपरमित्याचष्ट तं त्वां भजे। पदच्छेदः। दृष्ट्वा सम्भृतसम्भ्रमः कमलभूः त्वत्पादपाथोरुहे हर्षावेशवशं वदः निपतितः प्रीत्या कृतार्थी भवन् जानासि एव मनीषितं मम विभो ज्ञानं तत् आपादय द्वैताद्वैतभवत्स्वरूपपरम् इति आचष्ट तं त्वां भजे। अन्वयः। दृष्ट्वा सम्भृतसम्भ्रमः कमलभूः त्वत्पादपाथोरुहे हर्षावेशवशं वदः निपतितः प्रीत्या कृतार्थी भवन् हे विभो मम मनीषितं जानासि एव द्वैताद्वैतभवत्स्वरूपपरं तत् ज्ञानं मम आपादय इति आचष्ट तं त्वां भजे। भगवत्स्वरूपं दृष्ट्वा ब्रह्मा किं कृतवान्, वैकुण्ठमूर्तिं प्रति सः किं प्रार्थितवान् इति पश्यामः। दृष्ट्वा कं दृष्ट्वा? भगवन्तं वैकुण्ठमूर्तिं दृष्ट्वा कमलभूः ब्रह्मा सम्भृतसम्भ्रमः सम्भृतः सम्भ्रमः येन सः धृत साध्वसः परिभ्रान्तः भगवन्तं दृष्ट्वा कर्तव्यानि अर्घ्य पाद्य पूजादीनि किञ्चित् विस्मृतवानिव इति भावः। झटिति कर्तव्येषु उपचारपूजा स्तुत्यादिषु इति कर्तव्यता मूढतया कञ्चित्कालं किञ्चिदपि कर्तुमक्षमः सन् अवस्थितः कमलभूः। सम्भ्रान्ताः कर्तव्यं सम्यक् न जानन्ति अथवा न स्मरन्ति इति भावः। कमलभूः ब्रह्मा त्वत्पादपाथोरुहे तव पादारविन्दे पाथसि नाम जले रोहति पाथोरुहं पद्मं तव पादः एव पाथोरुहं तस्मिन् त्वत्पादपाथोरुहे पादारविन्दे हर्षावेशवशं वदः सन् परमानन्दपरवशः हर्षेण यः आवेशः तत्र वशं वदः सन्तोषजनित अत्युत्साहाधीनः हर्षस्य भवत्सन्निधानजन्यस्य आवेशस्य वशं वदः अधीनः सन् निपतितः साष्टाङ्गं दण्डवत् पतितः भगवद्दर्शनेन सन्तोषपरवशः साष्टाङ्गं नमस्कृतः निपतितः प्रीत्या कृतार्थी भवन् प्रीत्या सन्तोष अतिरेकेण उपलक्षितः प्रीत्या कृतार्थी भवन् भगवतः दर्शनेन कृतार्थताम् उपगतः आपन्नः सन् कृतः अर्थः प्रयोजनं येन सः कृतार्थः अकृतार्थः कृतार्थः भवन् इति कृतार्थी भवन्। एवं भगवद्दर्शनपर्यन्तम् अकृतार्थः
ब्रह्मा दर्शनेन कृतार्थः समजायत इति भावः। परितृप्तः जातः, कृतार्थी भवन्, हे विभो, हे सर्वान्तर्यामिन्, परिपूर्ण सर्वान्तर्यामितया सर्वजनबुद्धिसाक्षित्वं सूचयति। हे विभो, मम मनीषितं जानासि एव। इदानीं ब्रह्मणः वचनानि सन्ति। मम मनीषितं त्वं जानासि एव। मम अभिलषितं विभुः इत्यस्मात् मम हृद्गतं त्वं जानासि एव। जानासि ज्ञा अवबोधने इत्यस्मात् लट्लकारे परस्मैपदे मध्यमपुरुष एकवचनं रूपं। त्वं जानासि एव। सर्वजन बुद्धिसाक्षित्वात् त्वं मम मनीषितं जानासि एव। एवं च यद्यपि सर्वज्ञः भवान् इति हेतोः मनीषितं मया वक्तव्यं नास्ति, तथापि अहं वक्ष्यामि इति भावः। हे विभो, मम मनीषितं त्वं सम्यक् जानासि एव, तथापि अहं वक्ष्यामि। किं वदति? द्वैताद्वैतभवत्स्वरूपपरं तत् ज्ञानं मम आपादय इति। द्वैताद्वैतभवत्स्वरूपपरं ज्ञानं, द्वैतं च अद्वैतं च यत् भवतः स्वरूपं, द्वैताद्वैतभवत्स्वरूपं परं यस्य तत् तत् ज्ञानं, भगवतः यत् द्वैताद्वैतस्वरूपं तत्परं नाम तद्विषयकम् इत्यर्थः। परावरे ब्रह्मणि तत्परं तद्विषयं तत् यथार्थं ज्ञानम् आपादय इति श्रुतौ। प्रपञ्चः ब्रह्म इति द्विप्रकारेण वर्तमानस्य भगवत्स्वरूपस्य विषयकं तत् यथार्थं ज्ञानं मम आपादय, मह्यम् इत्यर्थे मम आपादय अनुग्रहरूपेण देहि। आङ्पूर्वात् पादयतेः निजन्तात् प्रार्थनायां लोट्लकारे परस्मैपदे मध्यमपुरुषे एकवचनं रूपं। मयि अनुग्रहेण उत्पादय ज्ञानं देहि इति एवं प्रकारेण आचष्ट, कमलभूः आचष्ट, आख्यातवान्, प्रार्थयामास। आङ्पूर्वात् चक्षिन्, लङ्लकारे आत्मनेपदे प्रथमपुरुषे एकवचनं रूपम्। भागवते द्वितीये स्कन्धे 9मे अध्याये उच्यते, ब्रह्मोवाच भगवन् सर्वभूतानाम् अध्यक्षो अवस्थितो गुहां वेद हि अप्रतिरुद्धेन प्रज्ञानेन चिकीर्षितम्। हे भगवन्, सर्वभूतानां गुहां, हृदयगुहाम् अवस्थितः अध्यक्षः, सर्वेन्द्रियवृत्तीनां नियन्ता, साक्षी च अप्रतिरुद्धेन प्रज्ञानेन ज्ञानेन मम चिकीर्षितं, मम अभिलषितं, मम मनीषितं वेद जानाति एव हि। तथापि नाथमानस्य नाथ नाथय नाथितं परावरे यथा रूपे जानीयां ते तु अरूपिणः। तथापि हे नाथ, नाथमानस्य याचमानस्य मे मम नाथितं प्रार्थनां नाथय देहि। अरूपिणः ते परावरे रूपे स्थूल सूक्ष्मरूपे यथा जानीयाम् इति। नारायणीये अग्रे उच्यते, यं विधिरेवं प्रार्थयामास तं त्वाम् अहं भजे। तम् ईश्वरं यं विधि एवम् आचष्ट तं त्वाम् अहं भजे, अहं कविः सेवे आराधयामि इति। भज सेवायाम् आत्मनेपदे अत्र लट्लकारे उत्तमपुरुष एकवचनं रूपम्।
भगवन्तं विष्णुं दृष्ट्वा कर्तव्यानि अर्घ्यपाद्यादीनि किञ्चिदिव विस्मृतवानिव सम्भृतसम्भ्रमः धृतसाध्वसः ब्रह्मा कमलभूः भगवच्चरणारविन्दयोः साष्टाङ्गं दण्डवत् पतितः अथ सन्तोषातिरेकेण कृतार्थतामापन्नः समजायत। हे विभो भगवतः सर्वान्तर्यामितया मम अभिलषितं भगवान् यद्यपि मदुक्तिं विनापि जानाति एव तथापि भगवतः द्वैतस्य तथा अद्वैतस्य च स्वरूपस्य ज्ञानं मह्यं प्रकाशय इति कमलभूः प्रार्थयामास। तं ब्रह्मणा प्रार्थितं भगवन्तं विष्णुम् अहं सेवे इति सारः। श्लोकं पठामः। दृष्ट्वा सम्भृतसम्भ्रमः कमलभूस्त्वत्पादपाथोरुहे हर्षावेशवशं वदो निपतितः प्रीत्या कृतार्थी भवन् जानास्येव मनीषितं मम विभो ज्ञानं तदापादय द्वैताद्वैतभवत्स्वरूपपरमित्याचष्टतं त्वां भजे। ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्ति। हरिः